श्री कृष्ण परमात्मने नमः ओम श्री आदिशंक्यरचित श्री अनंत संसार गुरपादुकास्त्र संसारसमुद्रता वैराग्य साम्राज्य पूजनाभ्याम नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशीशाकराभ्याम् श्री दौर्भाग्यदावाम् बुदमादिकाभ्याम् दूरीकृतानम्र विपत्ततीभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् नताययय श्रीपतिताम् समीय कदाचिदव्याश दरिद्रवर्याः मूकाश्च वाचस्पतिताम् हिताभ्या नमो नमः श्रीगुरुपादुकाभ्याम् नानाविमोहादि नानाविमोहादिनिवारिकाभ्याम् समर्जनाभीष्टप्रतिप्रदाभ्याम् नमो नमः

जायादिसंशोषणवाणवाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् शमाधिशक्करपदवैभवाभ्याम् समाधिदान व्रतदीक्षिताभ्याम् रमाधवान्त्री स्थिरभक्तिराभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् स्वाचार ेष्टाभ्याम् स्वाहासहायाक्षतुरन्दराभ्याम् स्वाताञ्च भाव प्रदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसत्त्व व्रजनारुणाभ्याम् विवेकवैराग्य निधिप्रदाभ्याम् बोधप्रदाभ्याम् द्रुतमोक्षदाभ्याम् नमो नमः नमःपादुकाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् नमो नमः श्रीगुरुपादुकाव्या हरि